हरि ओं मित्राणि, अहमिदानीं मम मित्रं चिद्दोः गृहं प्रति आगतवान् आसम्। तस्य बन्धोः गृहम्। अत्र वयं द्रष्टुं शक्नुमः सम्पूर्णम् इब्बनी, कन्नडभाषायाम् इब्बनी इति वदन्ति, आङ्ग्लभाषायां फाग् इति वदन्ति, संस्कृते धूमिका इति वदन्ति। धूमिका नाम इब्बनी, मञ्जु सम्पूर्णमस्ति, द्रष्टुं शक्नुमः। तस्मिन् अपरपार्श्वे पश्यामः चेत् वनमस्ति। अनन्तरं वयं गत्वा पश्यामः। इदानीमहम् अस्य चिद्दोः गृहं प्रति आगतवान् आसम् इति उक्तवान्। गृहे गोष्ठः अस्ति, नाम गोशाला, तत्र गत्वा पश्यामः। एषः गोष्ठः, एतस्याः नाम सीता। अधः एकः वत्सः अस्ति, तस्य नाम गणेशः। तस्मिन् पार्श्वे विद्यमानायाः नाम गौरी, अस्याः नाम लक्ष्मी। एतादृश गो सम्पन्नगृहमस्ति। इदानीं वयम् अग्रे गच्छामः। आवां गौ पर्वतं प्रति गच्छन्तौ आस्म, तदा एका प्राचीना दोला दृष्टा, बहु सम्यक् अस्ति। एकवारम् उपविश्य पश्यामः। भो चिद्गणपति, कथम् अनुभूयमानमस्ति? बहु सम्यक् अस्ति। इदानीं द्रष्टुं शक्नुमः, अहं तथा चिद्गणपतिः मिलित्वा पद्भ्यां गच्छन्तौ स्वः। अत्र बहु सुन्दरदृश्यं, पृष्ठतः सम्पूर्णं हरिद्वयं क्षेत्रं, पृष्ठतः धूमिका, बहु सुन्दरमस्ति। मित्राणि, अहमिदानीं कुल्यायां स्थितवान् अस्मि। अत्र द्रष्टुं शक्नुवन्ति, मम पादः तावदेव जलमस्ति। बहु सम्यक् अस्ति क्रीडितुं। वस्त्राणि न आनीतानि, नो चेत् अहं क्रीडामि स्म। इदानीं वयं जलक्रीडां समाप्य आगतवन्तः। इदानीं सूर्यमहोदयः अपि उपरि आगतवान् किञ्चित्, अतः सम्यक् प्रकाशः अस्ति। अतः सर्वं समाप्य अन्ते धावन्तः बहिः गतवन्तः। जयतु संस्कृतं, जयतु भारतम्।